ಶಿವಶಂಕರ ಪಾರ್ವತಿ ರಮಣಯ ನಿನಗೆ ನಮೋ ನಮೋ. ಚಂದ್ರಚೂಡ ಶಿವಶಂಕರ ಪಾರ್ವತಿ ರಮಣ ನಿನಗೆ ನಮೋ ನಮೋ. ಸುಂದರಕರ ಪಿರಾಗಧರ ಸುಂದರತರ ಪಿರಾಗ ಧರಗರ ಗಂಗಾಧರ ಗಜ ಚರ್ಮಾಂಬರಧರ ಗಂಗಾಧರ ಗಜ ಚರ್ಮಾಂಬರಧರ. ಚಂದ್ರಚೂಡ ಶಿವಶಂಕರ ಪಾರ್ವತಿ ರಮಣ ನಿನಗೆ ನಮೋ ನಮೋ. देवानां संप्रोच्च देवमण्डपान् संप्रोच्च यागमण्डपान् संप्रोच्च पूजास्थलेन संप्रोच्च पूजाद्रव्यान् संप्रोच्च आत्मानं संप्रोच्च. पश्चिमदिग्भागे दण्डकारण्ये शालीवाहनजगे बौद्धावतारे श्रीरामक्षेत्रे अस्मिन् वर्तमाने व्यावहारिके चान्द्रमानेन षष्ठिसंवत्सराणां मध्ये श्रीमतौ मङ्गलकर विघ्नस्तस्य न जायते. ॐ गणानां कंडाय नमः वं भक्तवत्सलाय नमः वं भवाय नमः वं शर्वाय नमः वं त्रिलोकेशाय नमः वं त्रिदिगण्डाय नमः वं शिवाप्रियाय नमः वं उग्राय नमः वं कपालिने नमः वं कामालये नमः वं अन्धकासुरसूदनाय नमः वं गंगाधराय नमः वं ललाटाक्षाय नमः वं कालकालाय नमः वं कृपानिधये नमः वं भीमाय नमः वं परशुहस्ताय नमः वं सुमनोहरं नमः शिवाय शिवाय नमः ओं शिवाय नमः ओं शिवाय नमः ओं नमः शिवाय. अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपः वीरान्मानो रुद्रवामिदोपतिरविश्वं तो नमसा विधेमते स्वाहा. जाताय वै नमो नमः स्वाहा. श्रीरुद्राय इदं नमः. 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 सर्वभूतानां ब्रह्मादिवय ब्रह्मणोदिवय ब्रह्म शिवो मे आत्मतथा शिवं स्वाहा. श्रीरुद्राय इदं नमः. सर्वविद्यानां ॐ वरुणाय स्वाहा ॐ वायवे स्वाहा ॐ कुबेराय स्वाहा ॐ ईशानाय स्वाहा मध्ये यज्ञपुरुषाय स्वाहा. यज्ञपुरुषाय इदं नमः. पूज्य
ओनावधिमत्तमहं ज्योति सर्वं वै पूर्णाहुति सर्वमप्राप्नोति तदं वै पूर्णाहुति अस्यमेव प्रतिष्ठते ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा सर्वं वै पूर्णगुं स्वाहा सर्वं वै पूर्णगुं स्वाहा सर्वं वै पूर्णगुं स्वाहा सर्वं वै पूर्णगुं स्वाहा ॐ जं च मे मयच्च मे प्रियं च मे कामच्च मे सोमनसच्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमच्च मे द्वैश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सोच्च मे प्रसोच्च मे क्षीरं च मे लेक्ष्मं मृतं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विशुद्धः परमा नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते विव अन्तर्बहिर्जगतः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चापवाहन् पुष्पवान् भवति चन्द्रमा वा अपां पुष्पवान् प्रजावाहन् पशुवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आवो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यदपदमायतनं वेद आयतनवान् भवति आपो वा अमुष्यदपदमायतनम् आयतनवान् भवति य एवं वेद योपदमायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यच्चन्द्रमसमायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसमायतनम् आयतनवान् भवति य एवं वेद योपमायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवमुनि
प्रवरार्चितलिङ्गं कामदहन करुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् तेजः आरोग्यम् देहि मे अव्यवाहन ओम यानि कानि च पापानि जन्मानि कृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिणपदे देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्र्यविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गम् परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कविकरणाय नमः बलविकरणाय नमः बलप्रमाणाय नमः अघोरेः घोरघोरेः
സമാഗമതീർത്ഥം പ്രണവം നാദമായുണരും തുടിയോ വേദകലാമൃത പുണ്യം പ്രകൃതിയും നിന്നിൽ വികൃതിയും നിന്നിൽ സ്വരങ്ങളിലായി ലയങ്ങളിലായി ശക്തി സ്വരൂപം ഓം ശിവോഹം ശ്രീ ശിവോഹം ഓം ശിവോഹം രുദ്രം ശ്രീകരം